ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र साधारणस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र सर्वादौ अस्माभिः सूत्रं यत् विगतपाठे आरब्धमासीत् तस्य अर्थः उदाहरणानि च दृष्टानि। सूत्रं सुबामन्त्रिते पराङ्गवत्स्वरे इति आरब्धम्। अस्य अर्थः दृष्टः। सुबन्तम् आमन्त्रिते परे परस्याङ्गवत् भवति इति तत्र अध्याहृत्य वयं क्रियापदं यदि चिन्तयामः तर्हि सूत्रार्थस्य इतोपि स्पष्टता भवति। कदा स्वरे कर्तव्ये इत्युक्तं, नाम स्वरकार्यं यदा कर्तव्यं भवति तदा। किमुदाहृतम् इति चेत् द्रवत्पाणि शुभस्पति इति। तत्र शुभः इति षष्ठ्यन्तं, पति इति सम्बोधनद्विवचनान्तं। तत्रोक्तं शुभ इति शुभेः क्विबन्तात् षष्ठ्यन्तस्य परशरीरानुप्रवेशे, नाम पति इति सम्बोधनद्विवचनान्तं यद् वर्तते तस्मिन् अनुप्रवेशः भवति अस्य सुबन्तस्य। षाष्ठिकम् आमन्त्रिताद्युदात्तत्वं, आमन्त्रिते च इत्यनेन आद्युदात्तत्वं भवति इति भावः। ततः उक्तं न च आष्टमिको निघातशङ्क्यः पूर्वम् आमन्त्रितस्य अविद्यमानत्वेन पादादित्वात् इति। ततः तत्र यत्ते दिवो दुहितः मर्तभोजनम् इति उदाहरणं तत्र पठितं। दुहितर्मर्तभोजनम् इति। ततः परतः इह दिवशब्दस्य आष्टमिकः निघातः तु भवत्येव इति। परन्तु षाष्ठम् आद्युदात्तत्वं न भवति। ततः सूत्रस्य उदाहरणान्तरं दृष्टं परशुना वृष्टन् इति। एवं किल। तदनन्तरं वार्तिकमत्र पठितं षष्ठ्यामन्त्रितकारकवचनम् इति। नाम षष्ठ्यन्तम् आमन्त्रितान्तं प्रति यत् कारकं तदत्र पराङ्गवद्भावं प्राप्नोति इत्युक्तं। कारकं चेति परिगणनं कर्तव्यम् इत्यर्थः इत्युक्तं। तत्र च नागेशग्रन्थः अस्माभिः अत्र दृष्टः। व्याख्यात्रापि अत्र समन्वयनं कृतं यत् आमन्त्रितस्य द्रव्यवचनत्वान्न कारकापेक्षा तथापि आमन्त्रिततया धातुवाच्या या क्रिया तस्याः तदपेक्षा अस्ति इति तत् कारकमित्यर्थः इत्युक्तं। ततः उक्तं तेनेहना अयमग्ने जरिता एतेनाग्ने ब्रह्मणा इति। तदनन्तरं समर्थानुवृत्त्या वा सिद्धं, समर्थानुवृत्त्या वा प्रकृते तत्र नाम अनिष्टस्वरः न भवति इति। पराङ्गवद्भावस्तु न भवत्येव, यतः अयम् अपि च एतेन इति षष्ठ्यन्ततां न भजते इति च। समीचीनं। ततः तत्र वार्तिकान्तरं पठितं पूर्वाङ्गवच्चेति वक्तव्यम् इति। नाम पूर्वाङ्गवद्भावः अपि भवति
इति वार्तिकस्य अर्थः दृष्टः। छन्दसि परस्यापि पूर्वाङ्गवद्भावः भवति इति। अङ्गशब्दः एकदेश वाची इति चापि अस्माभिः तत्र श्रुतमेव। ततः आते पितर्मरुतां प्रतीत्वा दुहितर्दिवः, तत्र नाम पितर्मरुताम् इत्यपि मरुतामिति पूर्वम् इति परं पदं पूर्वस्य पितर इत्यस्य अङ्गवद् भवति खलु। पितर इति आमन्त्रितनिघातेन अनुदात्तः, ततः परं मरुताम् इत्येतदपि अनुदात्तमेव भवति इत्यर्थः। उदाहरणदानस्य इदं प्रयोजनं। तद्वत् प्रतीत्वा दुहितर्दिवः, दुहितः दिवः, अत्रापि पूर्वाङ्गवद्भावः जायते। तेन तदेव आष्टमिकस्य आमन्त्रितस्य च इत्यस्य प्रवृत्तिः भवति, सर्वानुदात्तता च लभ्यते। तदनन्तरं वार्तिकं पठितम् अस्माभिः। अव्ययानान्न इति, नाम अव्ययानां तत्र परादिवद्भावः न भवति, उच्चैः अधीयानः। तेन किं भवति, तेन उच्चैः अधीयान इत्यत्र आमन्त्रितस्य च इति आद्युदात्तत्वं न इति भवति। परन्तु तत्र पुनः उक्तम् अव्ययीभावस्य त्विष्यते, अव्ययीभावसमासस्य तु भवत्येव इति भावः। तर्हि तत्र उच्यते, नाम उपाज्ञधीयानेति पराङ्गवद्भावेन आमन्त्रितस्य आद्युदात्तत्वं भवति इति च। सम्यक्। ततः सूत्रम् अग्रे पठितम् अस्माभिः, तच्च पठ्यमानम् अस्ति। उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य, एवं खलु। अस्य अर्थः दृष्टः। उदात्तस्थाने स्वरितस्थाने च यः यण्, ततः परस्य अनुदात्तस्य स्वरितः स्यात् इति। अभ्यभिः इति एकम् उदाहरणं दृष्टम्। अत्र अभ्यभि इत्यत्र उदात्तस्थाने स्वरितस्थाने च यः यण्, अत्र उदात्तस्थाने आगतः यः यण्, ततः परस्य अनुदात्तस्य स्वरितः भवति। तत्र कथम् उदात्तः अनुदात्तः तत्र प्राप्तः इति विषये च अस्माभिः विस्तरेण पठितम्। स्वरितस्य यणः परतः तत्र अनुदात्तस्य स्वरितविधानं अस्माभिः पठ्यमानं वर्तते। खलप्याशा इति, खलु। तत्र आशा इत्यस्य यः आकारः वर्तते, तस्य उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य इत्यनेन स्वरितविधानं क्रियते। एकवारम् अत्र खलपू इ इत्यत्रापि अस्य प्रवृत्तिं वयं सूत्रस्य पश्यामः। ततः परं खलपू आशा इति द्वयोः पदयोः मध्ये स्वरविधानमपि वयमत्र पश्यामः। एवं खलु इति अग्रे अत्र विमर्शः कर्तव्यः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अभ्यभीति अभिशब्दः उपसर्गाश्चाभिवर्जम् इत्याद्युदात्तनिषेधात् फिट्स्वरेण अन्तोदात्तः। स्वरे एकारः लुप्तः अस्ति मम पुस्तके योजनीयः। फिट्स्वरेण अन्तोदात्तः तस्य नित्यवीप्सयोः इति द्वित्वं, तस्य परमाम्रेडितम् अनुदात्तञ्च इति परस्य अनुदात्तत्वं, तस्मिन्नेव परे इकारस्य उदात्तस्य यणि कृते उदात्तयणः परत्वाद्यकारात् स्वरितः। खलपूशब्दः कृदुत्तरपदप्रकृतिस्वरेण अन्तोदात्तः, तस्य ओः सुपिति यण् स उदात्तयण्, ततः परः ङिप्रत्ययः सुप्त्वाद् अनुदात्तः, तस्य अनेन स्वरितः, तस्य अनेन स्वरितविधानं भवतीति भावः। एवं खलु।
ततः अग्रे अस्माभिः पठनीयं वर्तते। एवञ्च एतावान् विचारः अस्मिन् चतुर्थे पाठे साधारणस्वरप्रकरणस्य चतुर्थे पाठे प्रवृत्तः। अधुना अस्माकं क्रमे साधारणस्वरप्रकरणस्य अग्रिमः पञ्चमः पाठः आरब्धः भवति। तत्र अग्रे वक्ष्यते। ततः पूर्वं नाम अस्येति अस्य स्वरितस्य नाम स्वरितविधानं यद् कृतं वर्तते उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य इत्यनेन तद्विषये असिद्धत्वविचारः करिष्यते। तम् आदौ पठामः, मूलमेव पठामः, तथा व्याख्याम् अनुसरामः। किं कथयति? अस्य स्वरितस्य नाम स्वरितविधानम् अत्र यत् कृतं वर्तते त्रैपादिकत्वेन असिद्धत्वात्, नाम त्रिपाद्यां वर्तते खलु इदं स्वरितविधानम् उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य। त्रैपादिकत्वेन त्रैपादिकत्वेन असिद्धत्वात् शेषनिघातो शेषनिघातः न भवति। नाम अनुदात्तं पदमेकवर्जम् इति अत्र न प्रवर्तते, तस्य अत्र प्रवृत्तिः न भवति इति भावः। कुतः? असिद्धत्वम् अस्य स्वरितत्वमेव अत्र न लब्धं वर्तते इति कृत्वा। एवं खलु शेषनिघातः न भवति। व्याख्याता किं कथयति? उदात्तयणो हल्पूर्वात् इति उदात्तत्वं तु न भवति इति उदात्तत्वं तु न। कुतः? नोङ् धातोः इति निषेधात् इति प्रवृत्तिः, नाम उदात्तत्वप्रवृत्तिः उदात्तयणो हल्पूर्वात् इत्यनेन या उच्यते। नोङ् धातोः इति च निषेधः यः वर्तते सः निषेधः अनुपदमेव अग्रे पठिष्यते। कथयति? तस्य स्वरितेकारस्य यणिपरतः यणि ततः परस्य शाशब्दात् आकारस्य अनेनैव स्वरितः। नाम उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य इत्यनेन स्वरितः भवति इति। शब्दो हि आशायाः अधिगाख्या चेत् इति अन्तोदात्तत्वात् अनुदात्तादिः, नाम अनुदात्तादिः भवति। अतः तादृशस्य अनुदात्तादेः एव किल प्रकृते स्वरितविधानम् एतेन उच्यते। यतः सूत्रार्थकरणसमये किमुक्तं? परस्य अनुदात्तस्य स्वरितः स्यात्। अनुदात्तः आशा इत्यत्र आकारः कथं भवति इति तत् सूत्रमुक्तम्। आशाया अधिगाख्या चेत् फिट्सूत्रमिति भाति। अतः तेन सूत्रेण प्रकृते आद्युदात्त नाम अनुदात्तादित्वं भवति, तस्य स्वरितविधानं प्रकृतसूत्रेण भवति इति। अस्येति मूले अस्येति या पङ्क्तिः उक्ता तद्विषये कथयति। आशाशब्दप्रथमाकारस्थानिकस्य इत्यर्थः। शेष इति नाम शेषनिघातो न तत्र कथयति। किं कथयति? आशाशब्दस्य निघातो नेत्यर्थः, नाम निघातः प्रकृते न भवति इति अर्थः। अधुना अत्र सुबोधिनीकारः उद्ग्रन्थस्थविचारम् उपस्थापयति। नाम शेखरग्रन्थे कृतं विचारम् अत्र उपस्थापयति। शेखरग्रन्थे यथा विचारः वर्तते साक्षात् तथैव अत्र विचारम् उपस्थापयन् अस्ति। समीचीनम्। कथयति। अतः वयं यथामति अग्रे वर्तमानान् विचारान् पठामः। शेखरग्रन्थस्थाः विचाराः ये सन्ति सुबोधिनीकारेण उच्यमानाः तान् पठामः, यथामति अवगन्तुं यत्नं कुर्मः। मूलस्य अभिप्रायः अथवा मूले उक्तायाः पङ्क्तेः तु समन्वयनम् अस्माभिः कृतमेव। कथयति? ननु यणादेशं प्रति स्वरितस्य असिद्धत्वात् स्थानिन्येव यणप्रवृत्तः। यणकृतः खलु त्रिपादिस्थः सः, तद्दृष्टौ स्वरितः तु न जातः एव वर्तते। सः विचारः अत्र वर्तते। स्वरितः तु असिद्धः वर्तते। स्वरितस्य असिद्धत्वात् स्थानिन्येव यणप्रवृत्तः
एवं खलु। यथा औजढत् इत्यत्र हतशब्दे द्वित्वं प्रवर्तते, न तु ढशब्दे। औजढत् इति पूर्वं साधितं खलु। न च स्वरितयणः परस्य इत्याश्रयणात् सिद्धत्वं शक्यं। तथा सति उदात्तानुदात्तस्य स्वरितः इत्यनेन यत्र स्वरितः क्रियते तत्रापि हि असिद्धत्वं न स्यात्, न चेष्टापत्तिः लक्ष्यविरोधात्। प्रत्यग्निरुषसामग्रमख्यत् इत्यादौ स्वरितादर्शनात्। न च नोदात्तस्वरितोदयमिति निषेधशङ्क्यः। अग्रे पठिष्यते अयं निषेधः। अनन्तरस्य अर्थात् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायेन उदात्तादनुदात्तस्य इति यत्र प्राप्तिः तन्मात्रस्य निषेधात्। अन्यथा खलप्व्याशा अन्या अग्निर्ग्राह्या अस्मान् इति वाक्यं किञ्चन इत्यादावपि निषेधापत्तिः इति चेत् अत्राहुर्भाष्यकारः नाम भाष्यस्थः विचारः क्रियमाणः अस्ति। योगविभागः करिष्यते। उदात्तयणः परस्य अनुदात्तस्य स्वरितो भवति इति नाम प्रथमस्य सूत्रस्य अर्थः करिष्यते। ततः कथयति। ततः स्वरितयणः उदात्तयणः इत्यनुवर्तते। उदात्तयणः इत्येवं यः अभिनिर्वृत्तः स्वरितः तद्यणः परस्य अनुदात्तस्य स्वरितः स्यादित्यर्थः। एवञ्च अस्य आश्रयात् सिद्धत्वं नान्यस्य इति प्रकृते सिद्धत्वविचारं पुरस्कृत्य तत्र पूर्वपक्षमुपस्थाप्य तस्य समाधानं भाष्योक्तदिशा कृतं वर्तते शेखरकारेण। उद्ग्रन्थस्थः विषयः मूले तु अयं न चर्चितः, परन्तु यदि अत्रत्यं भाष्यमपि ईषदृष्टं भवेत् तर्हि अत्रत्यस्य विषयस्य अपि पूर्णतया स्पष्टता भवेत्। अस्तु, सकृत् व्याख्यात्रा विचारः क्रियमाणः अस्ति इति कृत्वा सकृत् पठितम्। अत्र अधिकस्य अवगमाय अधिकं चिन्तनं, नाम अत्र अपठितान् अपि विषयान् ज्ञात्वा श्रुत्वा वा अधिकं चिन्तनं कर्तुं शक्यते, पूर्णतया अवगन्तुं शक्यम् अपि स्यात्। वयं तु मूलस्य समन्वयनं कृत्वा व्याख्यायां मूलसम्बन्धः विषयः साक्षात् यः उक्तः तम् अवगत्य इदानीम् अग्रिमं सूत्रं प्रति गच्छन्तः स्मः। अग्रे सूत्रं भवति एकादेश उदात्तेनोदात्तः इति। सूत्रे त्रीणि पदानि सन्ति। प्रथमं पदं तावत् एकादेशः। प्रथमाविभक्तेः एकवचनान्तं भवति। उदात्तेन इति तृतीयाविभक्तेः एकवचनान्तं भवति। उदात्तः इति च प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। प्रकृते उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्येतस्मात् सूत्रात् अनुदात्तस्य इत्येतस्य अनुवर्तनं भवति। सम्यक्। तत्र सूत्रार्थः द्रष्टव्यः। कथयति मूलं द्रष्टव्यम्। उदात्तेन सह एकादेशः उदात्तः स्यात्। एकादेशः पूर्वपरयोः स्थाने भवति खलु। तत्र पूर्वं विद्यमानः उदात्तत्वं भजते यदि, तर्हि उदात्तेन सह परतः विद्यमानः यः कोऽपि स्वरः भवतु, यः कोऽपि अच् भवतु, सः यत्किञ्चित् स्वरवान् वा भवतु, एकादेशानन्तरं तत्र यः एकादेशः भवति सः एकादेशः उदात्तः एव भवति, उदात्तत्वेन एव तत्र परिगण्यते। सम्यक्। इति उदाहरणं। ततः पूर्वं क्षन्तव्य इति सूत्रार्थः। ततः इदानीम् उदाहरणात् पूर्वं व्याख्याता किं कथयन्नस्ति
इति अपि पश्यामि। कथयति उदात्तयोः एव स्थानित्वे आन्तरतम्यादेव सिद्धम्। एवं किल? नाम पूर्वस्वरः उदात्तः, परतः विद्यमानः स्वरः अपि उदात्तः, उभयोः स्थाने यः एकादेशः जातः तर्हि सः अपि उदात्तः एव भवति आन्तरतम्यात् सादृश्यात्, यथा स्थाने तथा आदेशः। कथयति अन्यतरस्य अनुदात्तत्वे स्वरितत्वे वा, एवं खलु? एकः उदात्तः अस्ति, अपरः अनुदात्तः, अथवा अपरः स्वरितः वा। एकः उदात्तः वर्तते, अपरः अनुदात्तः, अथवा सः एव अपरः स्वरितः वा अस्ति कस्मिंश्चित् उदाहरणे, एवं खलु? कथयति स्वरितत्वे वा आन्तरतम्यात् स्वरिते प्राप्ते, आन्तरतम्यात् स्वरितविधानं तत्र प्राप्तं भवति। तत्र आन्तरतम्यात् स्वरितस्यैव परिगणनं कथं भवति इति द्रष्टव्यं। विधिः अयं, नाम अयं विधिः अत्र आरभ्यते। कः? एकादेशः उदात्तेनोदात्तः। कथयति विधिः अयम् इति उदाहरन् इति ध्वनयन् उदाहरणद्वयमाह, नाम इति ध्वनयन् उदाहरणद्वयं कथयति इति भावः। नाम यः एकादेशः सः प्रकृते उदात्तः एव भवति इति। तत्र पूर्वम् उदात्तो वा अनुदात्तो वा परतः विद्यमानः स्वरितः वा अनुदात्तो वा कीदृशोऽपि वा भवतु, तत्र एकादेशप्रसङ्गे यः एकादेशः जातः द्वयोः स्वरयोः मध्ये, तयोः उदात्तविधानमेव भवति इति। उदाहरणं पश्यामः, उदाहरणे चिन्तनं कुर्मः। तत्र क्व वो श्व इत्यादि इत्यस्ति। प्रकृते वो श्वाः इत्यत्र अस्ति विचारः। क्व अश्वाः, क्षन्तव्यः, क्व वः अश्वाः, एवं त्रीणि पदानि अत्र वर्तन्ते। तत्र बहुवचनस्य वस्नसौ इत्यनेन सूत्रेण युष्मत् शब्दस्य स्थाने वस् इति आदेशः कृतः भवति खलु, अतः लभ्यते खलु एषः कः? वः इति। तत्र मूलतः वस् इति भवति, एवं खलु? व्याख्याता कथयति बहुवचनस्य वस्नसौ इत्यत्र अनुदात्तं सर्वमपादादौ इत्यधिकारात् वस् अनुदात्तः, वस् यः वर्तते सः अनुदात्तः वर्तते, एवं खलु? अश्वशब्दः यः वर्तते सः तु आद्युदात्तः वर्तते। कथं तद् कथयति व्याख्याता? अशेः क्वन् इति व्युत्पादनात् अश्वशब्दः आद्युदात्तः। सम्यक्? किं का स्थितिः अस्ति? वस् अश्व, एवं खलु? वस् अश्व इति स्थितौ वसोरुत्वं केन? ससजुषोरुः इत्यनेन रुत्वं भवति। वरु अश्व, अग्रे कथयति उत्वं, व उ अश्व, गुणः भवति आदगुणः इत्यनेन। वो अश्व, नाम उकारः कथमागतः? अतोरोरप्लुतादप्लुते इत्यनेन रोः स्थाने उ इति भवति। व उ अश्व अथवा अश्वाः बहुवचने चेत् गुणः वो अश्व, एवं खलु? ततः कथयति एङ् पदान्तादिति पूर्वरूपम्। एङ् पदान्तादिति इत्यनेन पूर्वपरयोः स्थाने पूर्वरूपं भवति, एवं खलु? अधुना प्रकृते अस्माभिः दृष्टं वस् इत्यत्र तु वस् इत्येतस्य किम् उक्तम्? उदात्तत्वम् उक्तं खलु? नैव, अनुदात्तत्वम् उक्तं। परतः अश्व इत्येतस्य आद्युदात्तत्वं वर्तते। तर्हि उभयोः एकादेशे सति कः स्वरः स्यात् इति चेत् एकादेश उदात्तेनोदात्तः इत्यनेन यः एकादेशभूतः ओ इति अस्ति प्रकृते, तस्य स्थाने तस्य उदात्तधर्मः एव भवति, उदात्तत्वमेव तत् प्राप्नोति इति भावः। समीचीनम् इति। अपरम् उदाहरणं पश्यामः।
तत्र व्याख्याता इङ्गितं करोति। क्वेति क्वावरं मरुतः इत्यस्ति खलु मूले। तत्र कथयन्नस्ति व्याख्या। क्वेति किमोत् नाम क्वावरम् इत्यत्र अस्ति विचारः। क्व अवरं, क्व इत्यत्र किम् इत्यस्य स्थाने किमोत् इत्यनेन सूत्रेण अत् प्रत्ययः भवति। किं शब्दस्य किं शब्दात् प्रकृते अत् इति प्रत्ययः भवति। क्वाति इत्यनेन किम् इत्यस्य शब्दस्य स्थाने क्व इति आदेशः भवति, क्व इति सिद्धं भवति। एवं खलु। अत् तित् तस्य अ इति अवशिष्यते। एवं खलु। अतः व्याख्याते किमोत्, क्वात् इति किमः कः आदेशः, तित्स्वरितं। क्व अ पररूपं किल स्यात्, क्व इति भवति। ततः क्व अवर इत्यवस्थायां ततः पूर्वं किमुक्तं, किमः कादेशः, किमः क्वादेशः, क्वाति तित्स्वरितम्। अवरशब्दः स्वाङ्गशिटामदन्तानाम् इत्याद्युदात्तः। एवं खलु। क्व इत्यत्र क्व नाम क्व इति इत्यस्य अकारः तित्स्वरितम् इत्यनेन स्वरितान्ततां भजते। परतः विद्यमानः अवर् इत्यस्य अकारः सः आद्युदात्ततां भजते। तर्हि एकः स्वरितः अपरः आद्युदात्तः। सम्यक्। तर्हि प्रकृते सवर्णदीर्घः भवति खलु, क्वावरं। सम्यक्। तयोर्दीर्घः उदात्तः। तर्हि उभयोः स्थाने सवर्णदीर्घत्वेन यः आकारः आयाति सः उदात्तः भवति। अतः क्वावरम् इति सिद्धं भवति। केन? एकादेश उदात्तेन उदात्तः इति प्रकृते यत् सूत्रं पठ्यमानं वर्तते तेन इति अयमस्ति विशेषः अस्मिन् सूत्रे। अधुना अग्रिमं सूत्रं पश्यामः। तत्र व्याख्याता इङ्गितं करोति, कथयति स्वरितो, मूले पश्यामश्चेत् स्वरितो वानुदात्ते पदादौ इत्यस्ति। तत्र स्वरितः इति प्रथमान्तं पदं भवति, वा इति अव्ययपदं भवति, अनुदात्ते इति सप्तम्यन्तं भवति, पदादौ इति चापि सप्तम्यन्तं पदं भवति। पदस्य आदिः पदादिः तस्मिन् पदादौ इति षष्ठी तत्पुरुषः अवगन्तव्यः। एकादेश उदात्तेन उदात्तः इत्यतः एकादेशः उदात्तेन इति पदद्वयम् अनुवर्तते। उदात्तस्वरितयोर्यणः स्वरितो अनुदात्तस्य इत्यतः अनुदात्तस्य इति अनुवर्तते। सूत्रस्य अर्थः द्रष्टव्यः। किं कथयति? तत्र अनुदात्ते पदादौ परे किल, पदादिः अनुदात्तः अपेक्षितः परतः। उदात्तेन सह एकादेशः, परतः पदादौ अनुदात्तस्वरः, पूर्वस्वरः तु उदात्तः यदि अस्ति तर्हि तेन उदात्तेन सह एकादेशः स्वरितो वा स्यात्। सः एकादेशः यः जायते सः विकल्पेन स्वरितः भवति, विकल्पेन स्वरितत्वं भजते इति भावः। समीचीनम्। तत्र उदाह्रियते वीदन् ज्योतिर्हृदये इत्यस्ति। वा न वा? विशब्दः निपातत्वात् आद्युदात्तः, निपाता नाम आद्युदात्तत्वं भवति। पूर्वमेकं वचनमागतमासीत्, अग्रे कदाचित् इतोपि विस्तरेण पठ्येत। वि इदम् इत्यनयोः प्रकृते सवर्णदीर्घः खलु भवति। तत्र फिषोन्त उदात्तः इति सूत्रेण इदम् इत्येतस्य इकारः उदात्तः भवति। तदेव कथयति इदं शब्दः फिट् स्वरेण अन्तोदात्तः।
तर्हि एकः उदात्तः अपरः अन्तोदात्तः। समीचीनं। तयोः एकादेशः स्वरितः। उभयोः स्थाने यः दीर्घ इ इति एकादेशः जायते सः स्वरितः भवति। एवं खलु? तत्र स्वरितचिह्नविशेषः अपि दृश्यते खलु इत्यस्ति। ततः अग्रे कथयति, उदाहरणान्तरे चिन्तनं कुर्वन्नस्ति ग्रन्थकारः, व्याख्याता। किं कथयति? दिविशब्दे ऊडिदं पदाद्यप्पु म्रैद्युद्भ्यः। एवं खलु? ऊडिदं पदाद्यप् म्रैद्युद्भ्यः इत्यस्ति सूत्रम्। इति विभक्तिरुदात्ता। नाम दिवि इत्यत्र विभक्तिः नाम ङि इति यः प्रत्ययः वर्तते तस्य उदात्तत्वं भवति। दिवि ईयते इति यत्र पदच्छेदो भवति। इङ्गतौ इति धातोः ईयते इति प्रयोगः भवति। सम्यक्। दिविशब्दे उदात्तत्वं वर्तते इकारस्य। ईयते ईङ्गतोः दीर्घः ईकारः ईङ्गतौ। ईयते इत्यत्र दिवादिः तिङतिङः इति निहितं, नाम निघातः, नाम अनुदात्तत्वं भवति ईकारस्य। अत्रैकादेशः उदात्तः इति कथयति। प्रकृते यः एकादेशः विधीयते सः उदात्तः भवति। अस्य श्लोको दिवीयते इत्यत्र नाम इ इति उदात्तः वर्तते। तर्हि प्रकृत न उदात्तः एव वा अथवा विकल्पेन स्वरितविधानं वा? यतः अनुदात्ते पदादौ परे उदात्तेन सहैकादेशः स्वरितो वा स्यात् इत्युक्तं खलु। इति चेत् किं कथयति? अत्रैकादेशः उदात्तः इकारयोः स्वरित इति। ततः मूले कथयति किं? व्यवस्थितविभाषात्वात् इकारयोः स्वरितः। एवं खलु? वि इदम् इत्यत्रापि एकः वि इत्यत्र इकारः अस्ति, इदम् इत्यत्र इकारः वर्तते। पुनः दिवीयते इत्यत्रापि दिवि इत्यत्र एकः इकारः वर्तते, अपरः अत्र इकारः वर्तते। किं कथयति? इकारयोः स्वरित इति मूले उक्तं खलु। व्यवस्थितविभाषात्वात् इकारयोः स्वरितः नाम व्यवस्थितविभाषा एषा वर्तते इति कृत्वा इकारयोः स्वरितविधानं प्रकृते वर्तते। दीर्घप्रवेशे तु उदात्तः तत्र कथयति इकारयोः स्वरित इति नाम कथयति ह्रस्वेकारयोः एव इत्यर्थः। ह्रस्व इकारयोः स्वरितत्वं भवति व्यवस्थितविभाषाकारणात्। दीर्घप्रवेशे तु उदात्तः दिवीयते। दीर्घः कुत्र अस्ति? दिवीयते नाम तत्र ईयते इत्यत्र दीर्घः वर्तते। तादृशसन्दर्भे तु उदात्तः भवति। कथं? केन कथयति? एकादेशो उदात्तेन उदात्तः इत्यनेन इत्यर्थः। इति व्यवस्थितविभाषया प्रकृते विशिष्टा स्वरव्यवस्था क्रियते। अग्रे कथयति इयञ्च बहृचानां व्यवस्था उक्ता नाम एतादृशी व्यवस्था नाम इकारद्वयमपि स्वरितत्वं भजते। दीर्घप्रवेशे तु उदात्तः भवति। इयं बहृचानां व्यवस्था उक्ता अन्येषामपि तदीयप्रातिशाख्यानुसारेण ज्ञेया। बहृच भिन्नाः ये वर्तन्ते वैदिकाः तेषां प्रातिशाख्यव्याकरणानुसारं विशिष्टा व्यवस्था अवगन्तव्या। पूर्वरूपे इति। ततः अग्रे पङ्क्तिः पठनीया। किं कथयति? किञ्च एङः पदान्तात् इति पूर्वरूपे स्वरितः एव। कथयति? ते वदन् मूले अस्ति खलु। ते वदन् सोऽयमागात्। ते वदन् इत्यादौ ते इति तच्छब्दः फिट्स्वरेण अन्तोदात्तः। समीचीनं। जसः सुप्तत्वात् अनुदात्तौ सुप्पितौ इति अनुदात्तः। कः? जस्। जस् क्वा अस्ति? ते इत्यत्र वर्तते। तयोरेकादेशः उदात्तः। अवदन् वदेर्लङि प्रथमपुरुषबहुवचनम् इति खलु। ते अवदन्। ते इति अतिङन्तात् परस्य
तस्य तिङ्गदिङ्गः इति निघातः नाम अनुदात्तत्वं भवति। सोऽयमिति अपरमुदाहरणमस्ति। स इति तच्छब्दस्य प्रथमैकवचनं, तच्छब्दः फिट्स्वरेण अन्तोदात्तः सु इति नाम प्रत्ययः भवति इति भावः। सुप्त्वात् अनुदात्तः तस्य ऋत्वे उत्वे गुणे च कृते एकादेशेन ओकारः उदात्तः। सो इत्यत्र ओकारः यः वर्तते सः उदात्तः भवति। अयम् इति इदमः नाम इदमशब्दस्य इदमः प्रथमैकवचनेन वचनं फिट्स्वरेण अन्तोदात्तः। तयोः एङ्गः पदान्तादिति पूर्वरूपे ओकारः स्वरितः भवति। उक्तञ्च प्रातिशाख्ये इकारयोश्च प्रश्लेष इति ह्रस्वयोः इकारयोः सवर्णदीर्घे उक्तं खलु। इकारयो प्रातिशाख्यवचनमस्ति मूले किं प्रातिशाख्यं नाम वैदिकवेदव्याकरणविशेषः भवति। इकारयोश्च प्रश्लेषे क्षैप्राभिः निहितेषु चेति ह्रस्वयोः इकारयोः सवर्णदीर्घे यथा वीदम् अपि च दिवीयते इत्यादिषु पठितं। दिवीयते इत्यत्र तु न वीदम् इत्यत्र पठितं खलु। ह्रस्वयोः इकारयोः सवर्णदीर्घे ह्रस्वयोः यत्र सवर्णदीर्घः सः प्रश्लेषः इत्युच्यते खलु। सवर्णदीर्घः प्रश्लेषः इत्युच्यते। उदात्तस्वरितस्थाने यः यण् सः क्षैप्रः सन्धिः नाम क्षैप्रः इत्युच्यते। यत्र एङ्गः पदान्तादति इति सः अभिनिहितसन्धिरुच्यते। तेषु स्वरितः स्वीक्रियते इत्यर्थः। वीदं ज्योतिः अभ्यभिः ते वदन् इति क्रमेण उदाहरणानि नाम प्रातिशाख्यस्य विषयः प्रकृते व्यवस्थितपरिभाषया साधितः वर्तते इति भावः। इति मूले उक्तः यः प्रश्लेषः क्षैप्रविषयश्च प्रातिशाख्यस्थः सः अत्र स्पष्टीकृतः। इदानीं वयम् अग्रिमं सूत्रं पठामः। प्रकृते अग्रे सूत्रं भवति, व्याख्याता इङ्गितं करोति। उदात्तादनुदात्तस्य मूले पश्यामश्चेत् तत्र उदात्तादनुदात्तस्य स्वरितः इति अस्ति। प्रकृते तयोर्युवावच् संहितायाम् इत्यतः संहितायाम् इत्यनुवर्तते। कथयति व्याख्याता यत्र वस्तुतः न स्यात्, अत्र इति स्यात्। अत्र तयोर्युवावचि संहितायाम् इत्यतः संहितायाम् इत्यनुवर्तते। तेन पदकाले अनुदात्तमेव एवम्। अतः य इत्यस्य स्थाने अ इति कुर्वन्तु अत्र इति। यदि भवतां टीकायाम् अथवा भवतां पाठे सम्यक् अस्ति तर्हि क्लेशो नास्ति। आम्, तर्हि संहितायाम् इत्यनुवर्तते। अतः तत्र सूत्रार्थः द्रष्टव्यः। किमुच्यते? उदात्तात् परस्य अनुदात्तस्य स्वरितः स्यात्। यदि उदात्तात् परतः अनुदात्तः स्वरः कश्चन वर्तते तर्हि सः स्वरितः भवति। अतीव सरलः विषयः अस्ति। तन्नाम उदात्तात् परस्य अनुदात्तस्य, उदात्तात् परतः अनुदात्तः स्वरः द्रष्टव्यः। तादृशानि उदाहरणानि यद्यपि पूर्वमपि दृष्टानि सन्ति अस्माभिः, नाम तादृशः विचारः मध्ये उदाहरणेषु आगतः अस्ति। अत्रापि उदाहरणं द्रष्टव्यमस्ति। अनुदात्तस्य स्वरितः स्यात्, स्वरितविधानं भवति इति। समीचीनम्। उदाहरणम् अग्निमीळे पुरोहितम्। अग्निम् ईळे इति अस्ति खलु। तत्र कथयति व्याख्याता कथयति अग्निशब्दः फिट् स्वरेण प्रत्ययस्वरेण वा अन्तोदात्तः। समीचीनम्। अग्निम् ईळे तत्र डकारस्य ळकारः भवति। तस्मिन् विषये अपि कथयिष्यति, व्याख्याता कथयिष्यति। अम् इति प्रत्ययः भवति अग्निम् इत्यत्र। अम् सुप्त्वात् अनुदात्तः व्याख्याता कथयति, नाम अनुदात्तादिः एषः भवति। समीचीनं। तर्हि अग्नि इति अन्तोदात्तः, अम् इति सुप्त्वात् अनुदात्तः, अनुदात्तौ सुप्पितौ।
अमिपूर्वः इति एकादेशः उदात्तः न वा? तत्र अमिपूर्वः इत्यनेन एकादेशः क्रियते, एकादेश उदात्तेन उदात्तः। समीचीनम्। अग्निम् इत्यत्र विद्यमानः यः इकारः सः उदात्तः भवति। ततः ईळे इति तु ईडुस्तुतौ लटि प्रथम लटि उत्तमपुरुषैकवचनं लटि उत्तमपुरुषस्य एकवचनस्य भवति इदं क्रियापदम्। तर्हि कथं डकारः न श्रूयते ळकारः श्रूयते? तत्र कथयति द्वयोश्चास्य स्वरयोः मध्यम् एत्य सम्पद्यते स डकारः लकारः, मध्यमेत्य सम्पद्यते स डकारः लकारः। नाम द्वयोः अस्य स्वरयोः मध्ये यः डकारः भवति सः ळकारः सम्पद्यते। तर्हि इ ए अनयोः मध्ये खलु डकारः, अस्य ळकारः भवति यदि द्वयोः स्वरयोः मध्ये डकारः भवति। समीचीनं। कथयति इति वक्ष्यमाणेन प्रातिशाख्येन डस्य लः, नाम प्रातिशाख्यग्रन्थे इदम् उच्यते। अतः डकारस्य लत्वं प्रकृते भवति इति भावः। सम्यक्। अग्रे कथयति तिङ्-तिङः इति निहतं, नाम ईडे इति अथवा ईळे इति यत् क्रियापदं वर्तते तत् तिङ्-तिङः इत्यनेन सर्वानुदात्तत्वं भजते, नाम सर्वानुदात्तत्वम् अस्य वर्तते इति भावः। सम्यक्। ततः ईकारस्य स्वरितः इति किमुक्तम्? उदात्तात् परस्य अनुदात्तस्य स्वरितः स्यात्। तिङ्-तिङः इत्यनेन अनुदात्तत्वम् अस्ति एव खलु। अतः प्रकृते एतेन ईळे इत्यस्य यः ईकारः वर्तते अनुदात्तः तस्य स्थाने स्वरितविधानं भवति। अतः अग्निमीळे इत्यत्र इ इत्यस्य ईकारस्य स्वरितत्वं भवन्तः द्रष्टुं शक्नुवन्ति। सम्यक्। अग्रे कथयति न च मकारेण व्यवधानम्, एवं खलु। नाम अग्निम् ईळे, तत्र मध्ये मकार इति व्यञ्जनेन व्यवधानमस्ति खलु। अतः तत्र उदात्तात् इकारात् परतः अयम् ईकारः न लभ्यते, अतः तस्य तत्र स्वरितत्वं कथं मकारेण व्यवधानमस्ति खलु इति न शङ्कनीयं। कुतः? कथयति स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषणात्। नाम एका परिभाषा क्रियते, नाम नियमः क्रियते। स्वरविधौ व्यञ्जनम् अविद्यमानवत्, स्वरविधौ व्यञ्जनं तत्र न परिगण्यते, तस्य परिगणनं न भवति, नाम तेन व्यवधानं न क्रियते। सः व्यञ्जनम् अविद्यमानवदेव भवति। अविद्यमानवत्वं यदि तस्य भवति तर्हि मध्ये व्यवधानमेव न भवति। सम्यक्। एवं सर्वत्र ज्ञेयम् इत्येवं प्रकारेण सर्वत्रापि अस्माभिः अवगन्तव्यं भवति, ज्ञेयं भवति इति। समीचीनम्। अग्रे कथयति ननु तित्स्वरितं, तित्स्वरितम् इति सपादसप्ताध्यायी अस्ति इत्यस्य अनन्तरमिदं वक्तव्यम्, एवं खलु। एवं स्वरितग्रहणं न कर्तव्यं भवति इति आशङ्क्याः अस्येति मूले। अस्यापि असिद्धत्वात् शेषनिघातो न। त्रिपादी खलु एषः। अतः एतत् स्वरितविधानम् अनुदात्तं पदमेकवर्जम् इति एतस्य दृष्टौ नास्ति एव। अतः स्वरितनिघातः न शेषनिघातः, नाम अन्येषाम् अनुदात्तत्वं प्रकृते स्वरितम् आदाय न भवति इत्युच्यते। व्याख्याता कथयति यदि तत्र क्रियेत अनुदात्तं पदमेकवर्जम् इत्येतत् प्रवर्तेत, अस्य तत्र प्रवृत्तिः स्यात्। इह प्रकरणे न प्रवर्तते स्वरितस्य असिद्धत्वात्, तेन द्वयोः अपि उदात्तस्वरितयोः श्रवणं सिद्धं, नाम उदात्तस्य स्वरितस्य च अपि अत्र श्रवणं भवत्येव इति भावः। समीचीनम्। इदानीम् अग्रे उदाहरणान्तरं कथयति तमीशानासः। प्रकृते तम् ईशानासः एवं विच्छेदः कर्तव्यः। तत्र
तत्र तम् इत्यत्र तच्छब्दः भवति खलु, तस्य द्वितीयाविभक्तेः एकवचनान्तं तम् इति भवति। तदेव व्याख्याता कथयति तम् इति तच्छब्दस्य द्वितीयैकवचनम् अन्तोदात्तम् एवं खलु, यतः तत्र अम् इति प्रत्ययः कृतः वर्तते, तस्य नाम आद्युदात्तश्च इत्यनेन उदात्तत्वं भवति खलु, अतः तम् इत्येतस्य अन्ते अत्र उदात्तस्वरः आगत्य तिष्ठति। अग्रे कथयति ईशानशब्दाज्जसि, नाम ईश ऐश्वर्य इति धातोः शान च इति प्रत्ययः भवति, ईशान इति सिद्ध्यति। जसि परतः आज्यसेरसुक् इत्यनेन असुगागमे कृते रूपं किम्? ईशानासः, ईशानाः इति भवेत्, परन्तु अत्र आज्यसेरसुक् इति असुगागमे सति ईशानास किम् ईशानासः इति सिद्ध्यति। ईश ऐश्वर्ये तदेव कथयन्नस्ति अग्रे, ईश ऐश्वर्ये अस्मात् छानस् चित्वात् अन्तोदात्तः खलु, चित्स्वरः अन्तोदात्तः भवति, सोऽपि आगमिष्यति, अग्रे पठिष्यते। जसः सुप्त्वात् अनुदात्तत्वं, समीचीनम्। ईकारस्य सकाराकारस्य च स्वरितत्वं, नाम तमीशान, ईशान इत्यत्र यः ईकारः वर्तते तस्य, अपि च सकारात् अकारः यः वर्तते तस्य, एवं खलु। एकादेश उदात्तेन इत्यनेन तम् इत्यस्य उदात्तत्वं भवति। चितः इत्यत्र इति सूत्रमेव वर्तते, तेन अन्तोदात्तत्वं भवति इति उक्तमेव। अतः तमीशानः इत्यत्र मी इत्यत्र यः ईकारः सः अनुदात्तः, अपि च न इत्यत्र यः आकारः सः च अनुदात्तः भवति इत्युच्यते। ईकारस्य सकाराकारस्य च स्वरितत्वम्, अनुदात्तत्वम् इति न, स्वरितत्वं प्रकृतसूत्रेण, केन सूत्रेण? यत् सूत्रम् अस्माभिः पठितं वर्तते। एतेन किमुच्यते? उदात्तात् परस्य अनुदात्तस्य स्वरितः स्यात्। अतः उदात्तात् परतः यः अनुदात्तः कः? ईकारः, अपि च नकारात् परतः यः आकारः तस्य प्रकृते स्वरितत्वविधानम् एतेन सूत्रेण भवति इति भावः। समीचीनम्। ततः अग्रिमं सूत्रम् अधुना अत्र पश्यामः, पठामः। अग्रे सूत्रं भवति, व्याख्याता इङ्गितं करोति, नोदात्ता, मूलं पश्यामश्चेत् नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् इति। अस्य सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। प्रथमं पदं प्रकृते भवति न, अव्ययपदं भवति। उदात्तस्वरितोदयम् इति भवति द्वितीयं पदं, प्रथमाविभक्तेः एकवचनान्तम्। अगार्ग्यकाश्यपगालवानाम् इति तृतीयं पदं भवति, षष्ठ्यन्तं, षष्ठी बहुवचनान्तम्, एवं खलु। तर्हि कथं विग्रहः? उदात्तश्च स्वरितश्च, उदात्तस्वरितौ, उदात्तस्वरितौ उदयौ यस्मात् तत् उदात्तस्वरितोदयं, सम्यक्। बहुव्रीहिः, इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः। उदयशब्दस्य अर्थः तु अचिरेण वक्ष्यते। परशब्दपर्यायः उदयशब्दः अत्र भवति, सः किमर्थः तत्सर्वमग्रे वक्ष्यते। गार्ग्यश्च काश्यपश्च गालवश्च, गार्ग्यकाश्यपगालवाः, तेषां गार्ग्यकाश्यपगालवानां, न गार्ग्यकाश्यपगालवानाम्, अगार्ग्यकाश्यपगालवानाम् इति, एवं खलु। एवं खलु। अतः प्रकृते इदं यत् सूत्रं वर्तते अष्टाध्याय्याम् उपान्तिमं सूत्रं भवति। इतः अग्रे ततः प्राक्तनम् इदं सूत्रं भवति। समीचीनम्।
तर्हि प्रकृतसूत्रं प्रति उदात्तादनुदात्तस्य स्वरितः इत्यतः अनुदात्तस्य स्वरितः इति पदद्वयस्य अनुवर्तनं भवति। समीचीनं। ततः सूत्रार्थमादौ पश्यामः, ततः व्याख्याता किं कथयन्नस्ति इत्यपि विचारयिष्यामः। तत्र कथयति व्याख्याता सूत्रार्थम् उदात्तपरः स्वरितपरश्च अनुदात्तः, नाम तादृशः अनुदात्तः यस्मात् परतः उदात्तः भवति, यस्माच्च परतः स्वरितः भवति, सः अनुदात्तः स्वरितः न स्यात्, सः स्वरितः न भवति। पूर्वं पठितैः विधिभिः अत्र यदि स्वरितविधानं प्राप्यमाणं भवति तर्हि तादृशस्य स्वरितस्य अत्र निषेधः क्रियते। एवं खलु? गतसूत्रमेव पठितं खलु, उदात्तादनुदात्तस्य स्वरितः अव्यवहितं पूर्वं सूत्रं पठितं खलु। तेन यदि स्वरितत्वं प्राप्तं भवति तर्हि यदि एतादृशी स्थितिः तत्र उत्पद्यते, किम् उदात्तपरितः स्वरितपरश्च अनुदात्तः, उदात्तपरः स्वरितपरश्च अनुदात्तः, स्वरितेतः न स्यात्, स्वरितो न भवति, स्वरितविधानं तस्य न भवति इति भावः। समीचीनम् इत्यस्ति। अधुना व्याख्याता किं कथयति पश्यामः। उदात्तस्वरितौ उदयौ यस्मात्, उदयौ अर्थात् परौ इति भावः। अनुदात्तमित्येतस्य विशेषणभूतं तदेव कथयति व्याख्याता। उदयशब्दः परशब्देन समानार्थः। परशब्दार्थे उदयशब्दः प्रकृते प्रयुक्तः वर्तते। समानार्थः प्रातिशाख्येषु प्रसिद्धः, नाम प्रातिशाख्ये तथा प्रयुज्यते, परन्तु सूत्रकारेण अत्रापि प्रयुक्तः वर्तते इति भावः। सम्यक् कथयति। लाघवार्थं परशब्दे प्रयोक्तव्ये, नाम तर्हि परशब्दः एव खलु प्रयोक्तव्यः आसीत्। उदयशब्दः गुरुभूतः शब्दः कुतः प्रयुक्तः इति चेत् प्रयोक्तव्ये, नाम स एव प्रयोक्तव्यः आसीत्, परन्तु मङ्गलार्थम् उदयशब्दः प्रयुक्तः। मङ्गलाचरणं कर्तुम् अत्र उदयशब्दः सूत्रकारेण प्रयुक्तः वर्तते। तथा चोक्तं भाष्ये, नाम कथम् अत्र ग्रन्थान्ते मङ्गलं कुतः क्रियमाणम् अस्ति इति चेत् भाष्ये उक्तं किम्, मङ्गलादीनि मङ्गलान्तानि शास्त्राणि प्रथन्ते वीरपुरुषाणि भवन्त्यायुष्मत्पुरुषाणि च। इदं कौमुद्याः आरम्भे अपि उत्तरार्धस्य आरम्भे अपि अस्माभिः वाक्यम् इदं पठितं भाष्यस्य, पुनः पुनः च व्याख्यातं वर्तते। एवं किल कथयति। इह नाम अत्र पाणिनीय अष्टाध्यायी ग्रन्थे वृद्धिशब्दः, नाम वृद्धिरादै च तत्र वृद्धिशब्देन मङ्गलं कृतं। मध्ये शिवशब्दः, तत्र सूत्रं वर्तते शिवशमरिष्टस्य करे। चतुर्थाध्यायस्य चतुर्थपादस्य 43 इदं सूत्रं भवति। नाम अष्टाध्याय्याः मध्यभागः अस्ति सः इति। अन्ते चायमुदयशब्दः, नाम अन्ते च अयं प्रकृतसूत्रे, नाम सर्वात्मना अन्तिमं सूत्रं न, ततः प्राक्तनम् उदयशब्दः इति पाणिनीये मङ्गलं कृतं। पाणिनीये अत्र शास्त्रारम्भे शास्त्रमध्ये शास्त्रान्ते च मङ्गलं कृतं वर्तते इति भावः। सम्यक् इत्यस्ति। तर्हि सूत्रार्थं प्रकृतमनुसरामः सूत्रार्थं प्रति। उदात्तपरः स्वरितपरश्च अनुदात्तः स्वरितेतः न स्यात्, सः स्वरितेतः न भवति इत्युक्तं। सम्यक्। गार्ग्यादिमते तु स्यादेव
गार्ग्यादीनां मते न, तत्र तु स्वरितः प्रवर्तते एव इति भावः। समीचीनं। तर्हि किमत्र भवति उदाहरणं तत् पश्यामः। तत्र प्रय आरुः, प्रय आरुः इत्यस्ति खलु, व्याख्यातः कथयति प्रय आरुरिति। आरु इति एकमेव पदं दृश्यते व्याख्याय। अस्तु पश्यामः। आम्, प्रकृते ये इत्यस्य, ये इति व्याख्यातः पश्यन्तु, व्याख्यातारं पश्यन्तु किं कथयति। ये इति यच्छब्दस्य प्रथमा बहुवचनान्तं फिट् स्वरेण अन्तोदात्तं। वा न वा? तत्र शाकल्यलोपकारणात् एकारः न दृश्यते। प्रये आरुः इति तत्र य इति यच्छब्दः वर्तते बहुवचनान्तं। सम्यक्। आरुरिति कथयति। अर्तेर्लिटि नाम ऋगतौ इति धातुः भवति, तस्य लिटि प्रथमपुरुषबहुवचनं झिः, बहुवचने झिः इति वा वक्तव्यं। झि प्रत्ययो भवति, अथवा प्रथमपुरुषबहुवचनं झिः इत्यपि वक्तुं शक्यते। तस्य परस्मैपदानाम् अणरथुसु स्थलर्थुसु णल्वमाः इत्युस् प्रत्ययस्वरेण उदात्तः। सम्यक् वा न वा? न च तिङ् इति निघातः शङ्क्यः। कुतः? यद्वृत्तान्नित्यम् इति निषेधात्। तस्य निषेधः अयं वर्तते, अग्रे कथयिष्यति। तर्हि प्रकृते यः आकारः वर्तते तस्य पश्यन्तु। आकारस्य उदात्तस्वरितपरस्य इति वक्ष्यमाणेन सन्नतरादेशः इति कथयति। सन्नतरः इति चेत् उदात्ततरः। तत्र काशिकायां यदि पश्यामः सूत्रार्थः एवमुच्यते। तत्र उदात्तपरस्य स्वरितपरस्य च अनुदात्तस्य सन्नतरः आदेशः भवति। अनुदात्ततरः, सन्नतरः नाम अनुदात्ततरः इति आदेशो भवति। एवं खलु? आं, तर्हि किमायातं नाम सन्नतरः भवति नाम प्रकर्षेण अनुदात्तत्वं भवति इति भावः। तर्हि प्रकृते आरुः इत्यत्र उदात्तपरकः अनुदात्तः वर्तते, अपि च ये इति उदात्तः वर्तते। अतः प्रकृते उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितस्वरः प्राप्तः भवति। परन्तु नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् इत्यनेन तस्य स्वरितस्य निषेधः क्रियते। अतः य उदात्तः, आ इति अनुदात्तः, रुः इति उदात्तः भवति। प्रय आरुः। इदम् उदात्तपरकस्य अनुदात्तस्य उदाहरणं वर्तते, यत्र स्वरितस्य निषेधः उच्यमानः वर्तते। अग्रिमम् उदाहरणं स्वरितपरकस्य अनुदात्तस्य उदाहरणं वर्तते, यत्र स्वरितस्य निषेधः वक्ष्यते। समीचीनं। तद्वर्तते वोष्वाः क्वाभीषवः। क्वचित् तत्र प्लुतपाठः अपि दृश्यते। वोष्वा क्वाभीषवः। सम्यक्। व्याख्याता कथयति अत्रापि श्वेत्याकारस्य श्वा इति अस्ति खलु, तस्य आकारस्य सन्नतरः तद् वक्ष्यते अग्रे। क्वा नाम अनुदात्ततरः इति भावः। तदा एवम् अनुदात्ततरः सत्यं। ततः क्वेति इति कथयति। किमोत् नाम अत् इति भवति, तस्य तत्तित् भवति तित्स्वरितं। स्वरितत्वं तत्र भवति। तर्हि कथं? क्व इत्यत्र अत् अस्ति इति कृत्वा तित्स्वरितम् इत्यनेन क्व इति स्वरितं वर्तते। अश्वशब्दः आद्युदात्तः वर्तते। शेषनिघातनियमद्वारा नाम अनुदात्तं पदमेकवर्जम् इति कारणात् वा इत्यस्य आकारः यः वर्तते सः अनुदात्तः वर्तते। अश्वा इत्यत्र आ इत्येतस्य। अत्र स्वरितः क्व वर्तते अकारः, तस्मात् परतः उदात्तादनुदात्तस्य स्वरितः
इत्यनेन सूत्रेण अश्वा इत्येतस्य यः आकारः तस्य अनुदात्तस्य स्वरितः प्राप्तः भवति। एवं खलु, उदात्तादनुदात्तस्य स्वरितः इत्यनेन। परन्तु प्रकृतसूत्रं यद् वर्तते, नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् इत्यनेन सूत्रेण सः स्वरितः तु अत्र न भवति इति। सम्यक् एवं खलु इत्युक्तम् इति। अपि च गार्ग्यादिमते तु अयं स्वरितः भवत्येव इति। एतावानेव च विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलम्। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रारहन्ती च निर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च साधारणस्वरप्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नः अभूत्।